ओम विश्व विष्णुर्वषट्कारो भूतभव्य भवत्प्रभो भूतकृतभूतभृद्भावो भूतात्मा भूतभावना भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षरयो च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहो वपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वः शिवः ईताळुर्भूर्तार्दिर्द्रव्यः सम्भवो भावनो भर्ता प्रभुः प्रभुरीश्वरः स्वयंभूः शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभोऽमरप्रभुः विश्वकर्मा मनुस्वष्टः स्तविष्टः ध्रुवः अग्राया शाश्वतः कृष्णो लोहिताक्षा प्रतर्दनः प्रभूतिस्तिकगुब्धां पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमाक्रमः अनुत्तमो दुराधर्षा कृतज्ञः कृतिरात्मवां सुरेशः शरणं शर्मविश्वरेता प्रजाभव अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादर्शुतः विशाखभिरमे आत्मा सर्वयोगनेत्रतः वसुर्वसुम्नाः सत्यः समात्मा संहिता समामोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिः शुचिश्रवाः अमृतः शाश्वतः स्थाणुर्वरारोहो महातपाः सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः वेदो वेदविद्व्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्वेहुश्चतुर्दृष्टचतुर्भुजः भ्राजष्णुर्भोजनं भोक्ता सहिष्णुर्जगदातिजहानुभो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वाम्नः प्रांशुर्मोघा शुचिर्वर्जितातीन्द्रः सङ्ग्रहः सर्वोदितात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधो मधुवतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देशवपुः श्रीमान् मे आत्मा महारधिक् महेशवासो महीभर्ता श्रीनिवासः सतां गतिः अनिरुद्धासुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दम्नो हंसा सुपर्णो भुजगोत्तमा हिरण्यनाभासुत्पाः पद्मनाभा प्रजापतिः अमृत्युः सर्वदिक्सिंहासन्धाता सन्धिमान् स्थिरः अजो दुर्मुषलः शास्ता विशुतात्मा सुरारिः गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषः सृग्वीवाचस्पतिरुदारधीः अग्रणीरगामणीः श्रीमान्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः संप्रमर्दनः संवर्तको वै निर्निलो धरणीधरः सुप्रसादा प्रसन्नात्मा विश्वभुग्विभु सत्कर्ता सत्कृतः साधुर्जय नुर्नारायणो नरः असंख्यो अप्रमेयात्मा विशिष्टः शिष्टकृच्युचि सिद्धार्थः सिद्धसंकल्पः सिद्धिदः सिद्धिसाधनः वृषाही वृषभो विष्णुर्विश्वरवा विशोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वागमी महेन्द्रो वसुदो वसुनैकरूपो बृहदरूपः श्रीविष्टा प्रकाशनः ओजस्तेजोदुतिधरः प्रकाशात्मा प्रतापनः रुद्धः स्पष्टाक्षरो मन्तश्चन्द्रांशुर्भास्करद्युतिः अमृतांशूद्भवो भानु शशबिन्दु सुरेश्वरः औषधं जगतः सेतु सत्यधर्मपराक्रमः भूतभव्य भवन्नाथः पवनः पावनो नरः कामः कामकृतकान्तः कामः कामप्रदः प्रभुः युगादिकृतगावर्तो नैकमायो महाशनः अदृश्यो अव्यक्तरूपश्च सहस्रजिदनन्तजित् इष्टो विशिष्टः शिष्टेष्टः शिखण्डी नहुषो विषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रथितः प्राणः प्राणदो वासुवानुजः अपाम्यधिरधिष्ठानं प्रवन्तः प्रतिष्ठितः स्कंदः स्कंदधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः अनुकूलः शतावर्तः पद्मी पद्मनभेक्षणः पद्मनाभो अरविन्दाक्षः पद्मगर्भः शरीरभृत्महद्दुरुद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलः शर्भो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षणयो लक्ष्मीवांसमितिञ्जयः भिक्षरो रोहितो मार्गो हेतुर्दामोदरः सह महीधरो महाभागो वेगवानमितासनः उद्भवाक्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः
व्यवसायो व्यवस्थानः संस्थानः स्थानदो ध्रुवः परध्रुवि परमस्पष्टस्तुष्टः पुष्टः शुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुहिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुर्धोक्षजः ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारः स्थावरिस्थाणुः प्रमाणं बीजमव्ययं मर्थो नर्थो महाकोशो महाभोगो महाधनः अनिर्विड्यास्तविष्टो अभूर्धर्मयूपो महामकः नक्षत्रनेमिर्नक्षत्री क्षमाक्षामः समीहनः यज्ञिज्यो महेजस्य क्रतुः सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुकृतः सुहृन्मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनः सुवशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मकृद्धर्मी सदसक्षरमक्षरम् अविज्ञाता सहस्रासुरविधाता कृतलक्षणः गभस्त्यनेमिः सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरु उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृतभोक्ता कपीन्द्रो भूरिदक्षिणः सोमपोमृतपः सोमः पुरुजितपुरुषोत्तमः विनियोजयः सत्यसन्धो दासारः सात्वातां पतिः जीयो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्भो निधिरनन्तात्मा महोदधिष्योऽन्तकः अजो महारः स्वाभाव्योजिता मित्रः प्रमोदनः आनन्दो नन्दनो नन्दा सत्यधर्मात्र विक्रमः महर्षि कपिलाचार्यः कृतज्ञो मेदिनीपति त्रिपतिस्त्रिदशाध्यक्षो महासिंहः कृतान्तकृत् महावराहो गोविन्दः सुशेषणः कनकाङ्गदी गुह्यो गभीरो गहनो युक्तश्चक्रगदाधरः वेदाः स्वाङ्गो वचितः कृष्णो दृढः शङ्कर्षुडोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमा सुधनुमाखण्डपरशुरुदारुणो द्रविडप्रदः दिविस्पृक्सवर्दुभ्यासो वाचस्पतिर्योनिजः त्रिसामासां गहसां निर्माणं भेषजं विषगसन्न्यासकृत्यमः शान्तो निष्ठा शान्तिः परायणम् शुभाङ्गः शान्तिदः स्रष्टा कुन्दः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो विषप्रियः अनिवर्तेन वृत्तात्मा संक्षेप्ता क्षेमकृच्छिवा श्रीवत्सवक्षाः श्रीवासः श्रीपतिः श्रीमताम्बरः श्रीदः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमाल्लोकत्रयाश्रयः स्वच्छः स्वङ्गः शतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्चन्न संशयः उदीर्णः सर्वतश्चक्षुरनीशः शाश्वती स्थिरः भूषयो भूषुडो भूर्तिर्विशोकः शोकनाशनः अर्चिषमानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नो अमितविक्रमः कालनेमिनिः वीरः शौरी शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिः हरिः कामदेवः कामपालः कामी कान्तः कृतागमः अनिरदेशवपुरविष्णुर्वीरो अनन्तो धनञ्जयः ब्रह्मणयो ब्रह्मकृत ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यः स्तोप्रियः स्तोत्रमस्तुतिः स्तोतारणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेव वसुर्वसुम्ना हवि सद्गतिः सत्कृतिः सत्ता सद्भूतिः तत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूतावासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पदो दृप्तो दुर्धरोऽथा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिर्मूर्तिमान् अनेकमूर्तिर्व्यक्तः शतमूर्तिः शताननः एको नैकः सवाकः किं यत्पद्मनुत्तममलोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदीवीरः विषमः शून्यो घृताशीरचलश्चलः अमानीमानदो मान्यो लोकस्वामी त्रिलोकधृक्सुमेधा मेधयो धन्या सत्यमेधाधराधरः
तेजो विशोधुतिधरः सर्वशस्त्रभृताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकः सिंहो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहुश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्विदिक्पात् समावर्तो नवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभांगो लोकसारंगः सुतंतु वस्तंतु वर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुंदरः सुंदो रत्ननाभा सुलोचनः अर्को वाजसनः श्रृंगी जयन्तः सर्वविजयी सुवर्णबिन्दुरुक्षोभ्यः सर्ववागीश्वरेश्वरः महाहृदो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः परजन्यः पावनो नीलामृता सुभद्वपुः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजिच्चित्रुतापन्नः न्यक्रोधो दुम्बरो अश्वत्थचाणु रान्ध्रनिषूदनः सहस्रारचिः सप्तजिह्वः सप्तैधाः सप्तवाहनः अमूर्तिर्नघो अचिन्त्यो भयकृतभयनाशनः अणुबृहत्कृशः स्थूलो गुणभिन्नुर्गुणो महानथितः स्वथितः स्वास्यः प्राग्वंशो वंशवर्धनः भारभृत्कथितो योगी योगीशः सर्वकामदः आश्रमः श्रमणाक्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियाहरोहरः प्रियकृत्प्रीतिवर्धनः विहाय सगतिर्ज्योतिः सुरुचिर्हुतु भुग्भ्यो रविरविरोचनः सूर्यः सविता रविलोचनः अनंतो हुतु भुग्भोक्ता सुखदो नैकजोग्रजः अनिर्विड्यः सतामर्षि लोकाधिष्ठानामद्भुतः सनातनतमः कपिलः कपिरप्यः स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः अरौद्रः कुण्डली चक्री विक्रमी ऊर्जिशासनः शब्दातिगः शब्दशः शिशिरः शर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणः क्षमिडाम्बरः विद्वतमो वीतभय पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपो अनन्तश्रीरजितमन्युर्भयापः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुव लक्ष्मी सुवीरो रुचिराङ्गदः जननो जञ्जनमादिर्भीमो भीम पराक्रमः आधारनिलयो वधाता पुष्पहासः प्रजागरः उद्वर्गः सत्पथाचारः प्राणदः प्रणवापड़ा प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञांगो यज्ञवाहनः यज्ञभृद्यज्ञकृद्यज्ञी यज्ञभुग्यज्ञसाधनः यज्ञान्तकृद्यज्ञगुह्य मन्नमन्नादयेव च आत्मयोनिः स्वयं जातो वैखानः सामगायनः देवकीनन्दनः स्रष्टाकृतीशः पापनाशनः शङ्खवृन्नन्दकी चक्री सारङ्गधनुमागदाधरः रथाङ्गपाणिरुक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुधो नमः इति।